श्री शनिवज्रपञ्जरकवचं ब्रह्मोवाच शृणुध्वामृषया सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकं विनियोगः अस्य श्रीशनैश्चर वज्रपञ्जरकवचस्य कवस्य परिशीनुष्टुप्-छन्दः श्रीशनैश्चरः देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः यस्यादिन्यासः शिरसि कस्य परिसये नमः मुखे अनुष्टुप्-छन्दसे नमः हृदि श्रीशनैश्चर देवतायै नमः सर्वांगे श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगाय नमः ध्यानं नीलांबरो नीलवपु किरीटी गृध्यस्त्रितस्त्रासकरो धनुष्मान् चतुर्भुजा सूर्यसुता प्रसन्ना सदा मम स्याद्वरदा प्रशान्तः कवचं शिराशनैश्चरः पातु फालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवसतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा ऊरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः फलश्रुतिः इत्येतत् कवचं दिव्यं पठेत सूर्यसुतस्य न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमे स्थः सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठिते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरैर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा इति श्रीशनिवज्रपञ्जरकवचं स्तोत्रं सम्पूर्णम्।